वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सच्चिदानन्दरूपाय गुरवे बुद्धिसाक्षिणे संसारतापदग्धानां शरण्याय नमो नमः। ओम श्री गुरुभ्यो नमः। अत्र अस्यां सभायाम् उपस्थिताः अस्माकं सर्वेषाम् अभिभावकाः परमवन्दनीयाः अस्माकं सर्वेषां प्रेरणाभूताः पूज्याः श्रीगुरुचरणाः। अद्य अस्माकं महत् सौभाग्यं वर्तते काश्यां विद्यानगर्यां तत्रापि विद्यायाः प्रदातुः गुरुः प्रदातॄणां गुरूणां गृहे एव आगत्य अस्माभिः शास्त्रचर्चा क्रियते इति एतादृशात् सौभाग्यात् अन्यत् किं वा अस्माकं सौभाग्यं स्यात् इति वारं वारं चिन्तयन् मोमुद्यते मे मनः। अद्य ह्यः दिनात् आरभ्य अत्र गुरुदेवानां गृहे श्री अखण्ड रामचरितमानसस्य पारायणप्रकल्पः आरचितः आसीत्। तस्यैव प्रकल्पस्य समापनावसरे अद्य गुरुदेवानां प्रेरणया वयं काञ्चन शास्त्रचर्चाम् आपादयामः इति विचार्य अत्र समुपस्थिताः वर्तामहे। अत्र वयं सर्वे शास्त्रार्थपिपासवः स्मः। अतएव एकैकं वक्तारः किमपि स्वकीयं विषयं प्रस्तुयुः। रामसेवकः रामसेवक मंगलाचरण आपले उपदेश ओम श्रीमते रामचंद्राय नमः। वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये समवित्तं नृसिंहमहं भजे। अस्यां सभायां समुपस्थितान् गुरुचरणान् एवञ्च अन्यान् साधवान् च प्रणम्य व्याकरणशास्त्रे किमपि वक्तुं प्रयते। तत्रापि प्रौढमनोरमाग्रन्थानुसारेण अस्माभिः उच्यते पूर्वत्र सिद्धम् इति सूत्रम् आदाय किमपि वक्तुम् इदानीं प्रयते। पूर्वत्र सिद्धम् इदं सूत्रं यदि स्वतंत्र विधि सूत्रं स्यात् अधिकार सूत्रं न स्यात् तदा गोर्दुगमान इति प्रयोगस्य सिद्धि आदौ पूर्वत्र सिद्धम् इत्यस्मिन् सूत्रे पदद्वयं वर्तते। पूर्वत्र इति अधिकरण शक्ति प्रधान अव्ययपदम् अव्ययपदम् तत्र परस्मिन् पूर्वस्मिन् कारक वर्तते। अतएव क्रियाया अध्याहारः क्रियते तदा पूर्वस्मिन् कर्तव्ये असिद्धं भवति। तत्र पूर्वत्वेन परस्यापि अध्याहारः क्रियते तदा पूर्वस्मिन् कर्तव्ये परम् असिद्धं भवति। तत्र जिज्ञासा भवति पूर्वत्वं यत् किञ्चित् नित्य अवधिं प्रति नित्य साकाङ्क्षम् अतएव तत्र पूर्वस्मिन् इति अवधि इदं सूत्रं पूर्वत्र सिद्धम् इदं सूत्रम् अवधि इदानीं तत्र इदं सूत्रं सपादसप्ताध्यायस्थं तदा सप्तानाम् अध्यायानां समाहार इति सपाद एतस्मात् सूत्रात् पूर्वं एतस्मात् पूर्वं यावन्ति सूत्राणि सन्ति
यहाँ अध्याय। यावत् अध्यायाः सन्ति ते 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 सप्ताध्यायस्ते ते सप्ताध्यायाः ते सप्ताध्यायाः एकश्च पादः औस् इदं च सूत्रम् अष्टमाध्यायस्य हा। द्वितीयपादस्य प्रथमं सूत्रम् प्रथमं इदं सूत्रम्। प्रथमम् अष्टमाध्यायस्य इत्यस्मात् पूर्वं तत्सर्वादि तस्मात् सपादिकाय पूर्वम् अष्टमाध्यायस्य एकः पादः अस्ति हा। इति कृत्वा हा। पादेन सहितः पादा सप्तानाम् अध्यायानां समाहारः इति सप्ताध्यायी तत्र पादेन सहिता इति सपादः तो सपादश्चासु सप्ताध्यायी च तदा सपाद सप्ताध्यायी अत्रापि एका शङ्का भवति अत्र कथं दीर्घ आकारः क्व गतः सपादा इति सपादा सप्ताध्यायी इति स्यात् कथं न स्यात् तर्हि पुंमद कर्मधारे पुंमद कर्मधारे जातीय यदेति समानाधिकरण जातीय इति सूत्रम् तदा पुंमद भाव क्रियते तदा सपाद सप्ताध्यायिस्तं शास्त्रं प्रति पर शास्त्रम् असिद्धं भवति इति सूत्रार्थ इदानीं यदि इदं सूत्रं स्वतंत्र विधि सूत्रं स्यात् अधिकार सूत्रं न स्यात् तदा गोदुग्मान इति प्रयोगस्य सिद्धि न भविष्यति कथं तर्हि उच्यते गामदोग्धि इति गोदुग् तत्र गोकर्म उपपद रहति